उबहूदाः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमाघमिष्टाः स्वधाभिर्यज्ञं प्रयतं जुषन्धां ये अग्निदग्धा येनग्निदग्धाः ये अमुं लोकं पितरः क्षियन्ति यागुंश्च विद्मियाघुं उजनप्रविद्मा मगासु यज्ञं सुकृतं जुषन्धाम् उबहूदाः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमाघमिष्टाः स्वधाभिर्यज्ञं प्रयतं जुषन्धां ये अग्निदग्धा येनग्निदग्धाः ये अमुं लोकं पितरः क्षियन्ति यागुंश्च विद्मियाघुं उजनप्रविद्मा मगासु यज्ञं सुकृतं जुषन्धाम् उबहूदाः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमाघमिष्टाः स्वधाभिर्यज्ञं प्रयतं जुषन्धां ये अग्निदग्धा येनग्निदग्धाः ये अमुं लोकं पितरः क्षियन्ति यागुंश्च विद्मियाघुं उजनप्रविद्मा मगासु यज्ञं सुकृतं जुषन्धाम् उबहूदाः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमाघमिष्टाः स्वधाभिर्यज्ञं प्रयतं जुषन्धां ये अग्निदग्धा येनग्निदग्धाः ये अमुं लोकं पितरः क्षियन्ति यागुंश्च विद्मियाघुं उजनप्रविद्मा मगासु यज्ञं सुकृतं जुषन्धाम् उबहूदाः पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमाघमिष्टाः स्वधाभिर्यज्ञं प्रयतं जुषन्धां ये अग्निदग्धा येनग्निदग्धाः ये अमुं लोकं पितरः क्षियन्ति यागुंश्च विद्मियाघुं उजनप्रविद्मा मगासु यज्ञं सुकृतं जुषन्धां पितृभ्यः स्वाहा मगाभ्यः स्वाहा नघाभ्यः स्वाहा गधाभ्यः स्वाहा आरुन्धतीभ्यः स्वाहा मम जन्मनक्षत्रदोषवशाद् सम्भावित समस्तदोषान्नाशय नाशय सकलकार्यानुकूल्यं प्रयच्छ सर्वत्र विजयं प्रयच्छ मम नक्षत्रानुकूलं कुरु मम सहकुटुम्बस्य सकलकार्यानुकूल्यं प्रयच्छ मघनक्षत्रदेवताभ्यः पितृभ्यो नमः।